इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि तिवारी। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी तस्य भूटानदेशीयः समकक्षः शेरिंग तोब्गे चेत्येतौ थिम्पूनगरे भारतेन सहयोगप्राप्तस्य अत्याधुनिकस्य मातृशिशु चिकित्सालयस्य उद्घाटनं विहितवन्तौ। विदेशमन्त्री डॉ एस जयशंकरः अद्य त्रिदिवसीययात्रायां सिंगापुरनगरं सम्प्राप्तवान्। अन्ताराष्ट्रियसमुदायेन रूसदेशे जातम् आतङ्क्याक्रमणं निन्दितम्। पञ्जाबराज्यस्य संगरूर जनपदस्य अनेकेषु ग्रामेषु विषाक्तमद्यपानैः 20 जनानां मृत्युः जाता। अपि च क्रिकेटस्पर्धायाम् IPL इति क्रिकेटस्पर्धामालिकायां पञ्जाब किंग्स् दलेन डेल्ली कैपिटल्स् दलस्य सम्मुखे 75,100 धावनाङ्कानां लक्ष्यं संस्थापितम्। अथ वार्ताः विशदीकृत्य। अद्य प्रातः प्रधानमन्त्री नरेन्द्रमोदी तस्य भूटानदेशीयः समकक्षः शेरिंग तोब्गे चेत्येतौ थिम्पूनगरे ग्याल्सुएन जेत्सून पेमा मातृशिशु चिकित्सालयस्य उद्घाटनं विहितवन्तौ। एषः अत्याधुनिकचिकित्सालयः भारतसर्वकारस्य वित्तसहयोगेन निर्मितो वर्तते। अस्य 150 रोगीशय्यायुतस्य सुसज्जितस्य चिकित्सालयस्य विकासः द्विचरणीय भारतीय सहयोगेन सञ्जातः। नवनिर्मितः एषः चिकित्सालयः भूटानदेशे मातृशिशु स्वास्थ्यसेवासु वरतरः वृद्धिं करिष्यति। विदेशमन्त्रालयः अत्रावसरे समुदीरितवान् यत् ग्याल्सुएन जेत्सून पेमा मातृशिशु चिकित्सालयः स्वास्थ्यक्षेत्रे भारत भूटानयोः सहयोगस्य एकम् उज्ज्वलम् उद्धरणम् अस्ति। उद्घाटनपुरस्सरं प्रधानमन्त्री नरेन्द्रमोदी नवदिल्ली नगरं प्रति प्रस्थानम् अकरोत्। एकस्मिन् आभासीय सन्देशमाध्यमेन श्रीमोदी उक्तवान् यत् एषा अतिमहत्वपूर्णा भूटान यात्रा आसीत्। सः तत्र भूटाननरेशेन जिग्मे खेसर नामग्येल वांगचुक इत्यनेन प्रधानमन्त्रिणा तोब्गे इत्यनेन अन्यैः प्रतिष्ठितजनैः चेत्येतैः सह सम्मेलनस्य अवसरं प्राप्तवान्। विदेशमन्त्री डॉ एस जयशंकरः अद्य त्रिदिवसीययात्रायां सिंगापुरनगरं सम्प्राप्तवान्। सर्वप्रथमम् असौ INA इत्याख्ये स्मारके नेताजी सुभाष चन्द्र बोस वर्याय अपि च भारतीयसेनायाः वीरसैनिकेभ्यः श्रद्धाञ्जलिं समर्पितवान्। सामाजिकसञ्चार सन्देशपटले डॉ जयशंकरः प्रोक्तवान् यत् अयं स्मारकः INA इत्येतस्य देशभक्तिसाहसयोः च भावनायाः प्रतीको वर्तते, यो हि आगामि वंशेभ्यः प्रेरणास्रोतरूपेण भविष्यति। अन्ताराष्ट्रियसमुदायेन रूसदेशे जातम् आतङ्क्याक्रमणं निन्दितम्, यस्मिन् 15,100 जनाः दिवङ्गताः जाताः। संयुक्तराष्ट्रमहासचिवेन एंटोनियो गुएत्रेस इत्यनेन मॉस्को नगरस्य क्रोकस सिटी हॉल इत्यत्र ह्यः जाते आतङ्कीयाक्रमणे दुःखम् अभिव्यक्तम्, अपि च कठोरवचोभिः निन्दा अपि कृता। संयुक्तराष्ट्रसुरक्षापरिषदि सर्वैः देशैः आतङ्कीनिग्रहणाय समाह्वानमपि कृतम्। प्रधानमन्त्री नरेन्द्रमोदी अस्य आतङ्कीयाक्रमणस्य भर्त्सनां कृतवान्, अपि च अमेरिका, यूरोपीयसङ्घ, ब्रिटेन, फ्रांस, स्पेन, संयुक्त अरब अमीरात देशैरपि निन्दा कृता। फ्रांसदेशीयेन राष्ट्रपतिना इमैनुअल मैक्रो इत्यनेन पीडितजनेभ्यः सर्वेभ्यः रूसदेशीयेभ्यश्च स्वीयदेशस्य ऐक्यभावः प्रकटितः। स्पेनदेशः प्रावोचत् यत् मॉस्को नगरस्य इयं घटना आश्चर्ययुता अस्ति। तत्रैव इटलीदेशस्य प्रधानमन्त्री जॉर्जिया मेलोनी कथितवती यत् इदम् आतङ्कवादस्य निन्दनीयकार्यम् अस्ति। प्रभावितेभ्यः जनेभ्यः स्वकीय ऐक्यभावं प्रकटितवती। पञ्जाब राज्यस्य संगरूर जनपदस्य अनेकेषु ग्रामेषु विषाक्तमद्यपानैः 20 जनानां मृत्युः जाता। आरक्षिदलस्य एकं विशिष्टदलम् अस्य प्रकरणस्य निरीक्षणं विदधाति। साम्प्रतं यावत् 8 जनाः एतस्मिन् प्रकरणे निगडिताः जाताः।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूस् ऑन् AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अद्य शहीद ए आजम भगत सिंह राजगुरु सुखदेव इत्येतेषां वीरगति दिवसो वर्तते। अद्यैव 31-19-तमे वर्षे भगत सिंह राजगुरु सुखदेव वीरजनाः लाहौर सेंट्रल इत्याख्ये कारागृहे वीरगतिं प्राप्तवन्तः आसन्। अत्रावसरे पञ्जाबं समेत्य सम्पूर्णराष्ट्रं तेभ्यः श्रद्धाञ्जलिं समर्पयति। आगम्यमानस्य लोकसभा निर्वाचनस्य आलोके जम्मूकश्मीर आरक्षिबलेन निर्वाचन प्रक्रियायाः निर्बाधसञ्चालनं सुनिश्चेतुम् आरक्षि नियन्त्रणकक्षे कश्मीरे एकम् अहर्निशं निर्वाचनसम्बद्ध साहाय्यसंख्या प्रसारिता। जम्मूकश्मीर आरक्षिबलस्य कश्मीरक्षेत्रकस्य आरक्षि नियन्त्रणकक्षे अहर्निशं निर्वाचनसहायतासंख्या 8899868589 इति प्रसारिता। सञ्चारस्य सहायतायाश्च सौविध्यस्य प्रदानेन आरक्षिबलेन मतदातृभ्यः तेषां लोकतान्त्रिक अधिकारस्य प्रयोगाय सुरक्षितवातावरणं सुनिश्चीकरणं विहितम्। छत्तीसगढ़स्य दन्तेवाड़ा जनपदे ह्यः रात्रौ सञ्जाते विस्फोटे बस्तर फाइटर्स इत्याख्यस्य 2 सैनिकौ व्रणितौ जातौ। अस्माकं संवाददाता संसूचितवान् यत् विस्फोटोऽयं तदा सञ्जातः यदा CRPF बस्तर फाइटर्स इत्येतेषां संयुक्तदलं किरन्दूलक्षेत्रे अन्वेषणाभियानं प्रचलद् आसीत्। व्रणितौ सैनिकौ उपचाराय राजधानीं रायपुरं सम्प्रेषितवन्तौ। अत्रावधौ बीजापुर जनपदस्य पीडिया क्षेत्रे सुरक्षाबल माओवादिन्योः मध्ये संघर्षः प्रचलति। 2 माओवादिनौ मारितौ एतस्मिन् संघर्षे। बैडमिण्टन् प्रतिस्पर्धायां स्विस ओपन प्रतिस्पर्धायां गतरात्रौ स्विट्जरलैण्ड देशस्य बेसल नगरे पुरुष एकल प्रतियोगितायाः उपान्त्यचक्रे भारतदेशस्य किदाम्बी श्रीकान्तः प्रविष्टः। मात्र 35 निमेषे श्रीकान्तेन प्रागुपान्त्यचक्रे ली चियाहाओ इत्यमुं 21-10, 21-14 इत्येतैः अंकैः पराजितवान्। अद्य स्विस ओपन प्रतियोगितायाः अन्तिमा स्पर्धा भारतदेशस्य किदाम्बी श्रीकान्त लिन चुन यी इत्येतयोः मध्ये भविष्यति। क्रिकेट प्रतिस्पर्धायां IPL इति क्रिकेट स्पर्धा मालिकायां ह्यः रात्रौ औद्घाटनिकायां स्पर्धायां चेन्नई सुपर किंग्स दलेन रॉयल चैलेंजर्स बेंगलुरु दलं 6 स्तोभैः पराजितम्। चेन्नई नगरस्य MA चिदम्बरम क्रीडाङ्गणे रॉयल चैलेंजर्स बेंगलुरु दलेन वल्लनक्रीडा स्वीकृता आसीत्। तत्रैव अद्य 2 प्रतिस्पर्धे प्रचलतः। प्रथमायां स्पर्धायां पंजाब किंग्स दलं डेल्ही कैपिटल्स दलं सम्मुखीकरोति। प्रतिस्पर्धायां एतस्यां डेल्ही कैपिटल्स दलेन 75 धावनाङ्कानां लक्ष्यं स्थापितम्। अपि च द्वितीया प्रतिस्पर्धा कोलकाता नाइट राइडर्स दलस्य सनराइजर्स हैदराबाद दलेन सह कोलकातायां 7:30 भविष्यति। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी तस्य भूटानदेशीय समकक्ष शेरिंग टोब्गे चेत्येतौ थिम्पू नगरे भारतेन सहयोगप्राप्तस्य अत्याधुनिकस्य मातृशिशु चिकित्सालयस्य उद्घाटनं विहितवन्तौ। विदेशमन्त्री डॉ S जयशंकरः अद्य 3-दिवसीय यात्रायां सिंगापुरनगरं सम्प्राप्तवान्। अन्ताराष्ट्रिय समुदायेन रूसदेशे जातम् आतङ्कीयाक्रमणं निन्दितम्। पञ्जाबराज्यस्य संगरूर जनपदस्य अनेकेषु ग्रामेषु विषाक्त मद्यपानैः 20 जनानां मृत्यु जाता। इति वार्ताः।